अथ पंचमोऽध्याय विनियोगः। ओमस्य श्री उत्तरचरित्रस्य रुद्र ऋषिः माँ सरस्वती देवतानुष्ठुप् छन्दः भीमाशक्तिः ब्राह्मरी बीजम् सूर्यस्तत्त्वम् सामवेदः स्वरूपम् माँ सरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। ध्यानम् घण्टाशूलहलानि शङ्खमुसले चक्रं धनुः सायकं हस्ताब्जैर्द धतिं गणान् तविलसच्च शीतांशुतोल्यप्रभां गौरीदेहसमुद्भवां त्रिजगतां माधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिने। ॐ क्लीं ऋषिरुवाच पुरा शुम्भ निशुम्भाभ्यां मसूराभ्यां सचीपतेः त्रैलोक्यं य अज्ञभागाश्च हयतामतबलाश्रयात् तावेव सूर्यतां तदव दधिकारं तथेन्दवम् कौबेरं थयाम्यं च चक्रातेव ऋणस्य च तावेव पवनर्दधिं च चक्रतुर्वः निकर्म च ततो देवा विनिर्धूता भ्रष्टराजाः पराजिताः हयताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ यां तां देवी संस्मरन्त्यपराजितां तयास्माकं वरो दत्तो यथा आपत्सु स्मृताखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरं जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुभुः। देवाऊचुः नमो देव्ये महादेव्ये शिवाय सततं नमः प्रकृतये भद्रायै नियतः प्रणतः समतां रौद्रायै नमो नित्याय गौर्यै धात्रये नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै शुकाय सततं नमः कल्याण्ये प्रणतां वृद्धये सिद्धये कुर्मो नमो नमः नैऋत्ये भूभृतां लक्ष्मी सर्वाण्येते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्ये यात्ये तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु चैतन्यविधीयते नमस्तस्यै नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु निन्द्रारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु च छायारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु अक्षान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता
नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मात्ररूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यैव व्याप्ति देव्यै नमो नमः। चितिरूपेण या कृत्स्नमेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः। स्तुतासुरैः पूर्वमभीष्टसंशयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्य विहन्तु चापदः। या साम्प्रतं चोद्ध तदेत्यतापि ते रश्माभिरीशा च सूर्यर्नमस्यते। या च समृता तत्क्षणमेव हन्ति नः सर्वापदो भक्ति विनम्रमूर्तिभिः। ऋषिरुवाच एवमसतवादियुक्तानां देवानां तत्र पार्वती स नातुमभ्याययतो हे जाह्नव्या नृपनन्दन। सा ब्रवीतान् सुरान् शुभ्रुर्भवद्भिः स्तूयते अत्र का शरीरको शततास्याः समुद्भूता ब्रवीचशिवाः स्तोत्रं ममेतत् क्रियते शुम्भदैत्य निराकृतेः। देवेः समे तेः समरे निशुम्भेन पराजितेः शरीरको शाद्यत तस्याः पार्वत्यानिः शताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते। तस्यां विनिर्गतायां तु कृष्णाभूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया। ततोऽम्बिकां परं रूपं बिभ्राणं सुमनोहरं ददर्श चण्डोमुण्डश्च भृत्यो शुम्भनिशुम्भयोः। ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहराः काप्यास्ते स्त्रीमहाराज भासयन्ति हिमाचलं नैव तादृक्कवचिद्रूपं दृष्टं केनचिदुत्तमम्। ज्ञायतां काप यशो देवी गृह्यतां च सुरेश्वरः स्त्रीरत्नमतिर्चावङ्गी दयोतयन्ति दिशस्तविषा। सा तु तिष्ठति दैत्येन्द्र तां भवान् दुष्टुमर्हति। यानि रत्नानिमण्यो गजाश्वादिनिवे प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे। ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजाततरुश्चायं तथैवोच्चैः श्रवाहयः। विमानमहं ससंयुक्तमेतत्तिष्ठन्ति तेऽङ्गणे रत्नभूतमहानीतं यदासीद्वे दशोऽद्भुतं निधिरेश महापद्म समानीतो धनेश्वरात् किञ्जल्किनी
ददो चाब्धिर्मालामम्लान् पङ्कजां छत्रं चेवारुणं गेहे काञ्चनस्त्रावि तिष्ठति तथा यमसियन् दानवरो यः पुरा आसीत् प्रजापतेः मृत्युरुत्कान्तिदा नाम शक्तिरीशत वयाहयता पाशशलीलराजस्य भ्रान्तुस्तव परिग्रहे निशुम्भस्याब्धिजाताश्च समस्तारत् न जातयः वह्निरपि ददो तुभ्यमग्निशोचे च वाससि एवं दैत्येन द्ररत्नानि समस्तान् या हयतानि तेष त्रिरत्नमे सा कल्याणीत वया कस्मान्न गृह्यते ऋषिरुवाच निशम्येति वचः शुम्भः स तदा चण्डमुण्डयोः प्रेषयामा स सुग्रीवं दूतं देव्या महासुरम् इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चाम्येति समप्रीत्या तथा कार्यमत्वया लघु स तत्र गत्वायत्रास्ते शैलोददेशे अतिशोभने सा देवी तां ततः प्राहस लक्ष्म्यां मधुरया गिराम् दूतोवाच देवी दैत्येश वरः शुम्भस त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन वत्सकाशमिहागतः अव्याहता अज्ञः सर्वासु यः स दादे वयोनिषु निर्दिताखिलदैत्यारिः स यदाह शृणुष्व तत् मम त्रैलोक्यमखिलं मम देवा वशानुगाः यज्ञभागा नहं सर्वा नुपाश्नामि पृथक् पृथक् त्रैलोक्येव रत्नानि मम वश्यान् यशेषतः तथैव जरतनं च हयत्वा देवेन्द्रवाहनं क्षीरोदमथनोद्भूतमश्वरत्नं ममामरेः उच्चैः श्रवसम् अघ्यं तत् प्रणिपत्य समर्पितं यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्ये वशो वनेश त्रिरत्नभूतामत्वां देवी लोके मन्यामहे वयं सातमस्मानुपागच्छ यतो रत्नभुजो वयं मां वा ममानुजं चापि निशुम्भमुरुविक्रमं भजतवं चलापाङ्गी रत्नभूता शिवे यतः परमेश्वर्यमतुलं प्राप्स्यसे मत्परिग्रहात् एतद् बुद्धया समालोच्य मत्परिग्रहतां व्रज ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तः स्मिता जगो दुर्गा भगवती भद्रा जयेदं धारयते जगत् देव्योवाच सत्यमुक्तं त्वयात्नात्र मिथ्या कियचित् वयोदितं त्रैलोक्याधिपतिः शुम्भो निशुम्भश्च पितादृश किमत्वत्रयत् प्रति अज्ञातं मिथ्या तत् क्रियते कथं श्रूयतामल्पबुद्धित्वात् प्रति अज्ञाया कृतापुरां यो मां जयति संग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके समे भर्ता भविष्यति तदा गच्छतु शुम्भो अत्र निशुम्भो वा महासुरः मां चित्वा किं चिरे अणात्र पाणिं गृह्णातु मे लघु दूतोवाच अवलिप्ता सीमे वमत्वं देवी ब्रूहि ममाग्रतः त्रैलोक्ये कः
पुमामसतिष्ठे दग्रे शुम्भ निशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवा नवे युधि तिष्ठन्ति सम्मुखे देवी किं पुनः सत्रितवमेकिका इन्द्राद्याः सकला देवास्तस्थुर्येषां न संयुगे शुम्भादीनां कथं तेषां स त्रिप्रयास्यसि सम्मुखं सातं गच्छ मयैवोक्ता पार्श्वं शुम्भनिशुम्भयोः कैशाकर्ष अणनिर्धूत घोरवामा गमिष्यसि देव्योवाच एवमेतद् बलिशुम्भो निशुम्भश्चातिवीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुराम् स्वतं गच्छ मयोक्तं ते यदेतत्सर्वमादृतः तदा चक्ष्वा सुरेन्द्राय स च योक्तं करोतु तत्। ओम जय जय मार्कंडेय पुराणे सावर्णिके मन्वन्तरे सत्या सन्तु यजमानस्य कामाः इति पंचमो अध्याय।